ॐ श्रीरामाय नमः। ॐ रामभद्राय नमः। ॐ रामचन्द्राय नमः। ॐ शाश्वताय नमः। ॐ राजीवलोचनाय नमः। ॐ श्रीमते नमः। ॐ राजेन्द्राय नमः। ॐ रघुपुङ्गवाय नमः। ॐ जानकीवल्लभाय नमः। ॐ जैत्राय नमः। ॐ जितामित्राय नमः। ॐ जनार्दनाय नमः। ॐ विश्वामित्रप्रियाय नमः। ॐ दान्ताय नमः। ॐ शरणत्राणतत्पराय नमः। ॐ वालिप्रमथनाय नमः। ॐ वाग्मिने नमः। ॐ सत्यवाचे नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यव्रताय नमः। ॐ व्रतधराय नमः। ॐ सदा हनुमदाश्रिताय नमः। ॐ कौसलेयाय नमः। ॐ खरध्वंसिने नमः। ॐ विराधवधपण्डिताय नमः। ॐ विभीषणपरित्रात्रे नमः। ॐ हरकोदण्डखण्डनाय नमः। ॐ सप्ततालप्रभेत्रे नमः। ॐ दशग्रीवशिरोहराय नमः। ॐ जामदग्न्यमहादर्पदलनाय नमः। ॐ ताटकान्तकाय नमः। ॐ वेदान्तसाराय नमः। ॐ वेदात्मने नमः। ॐ भवरोगस्य भेषजाय नमः। ॐ दूषणत्रिशिरोहन्त्रे नमः। ॐ त्रिमूर्तये नमः। ॐ त्रिगुणात्मकाय नमः। ॐ त्रिविक्रमाय नमः। ॐ त्रिलोकात्मने नमः। ॐ पुण्यचारित्रकीर्तनाय नमः। ॐ त्रिलोकरक्षकाय नमः। ॐ धन्विने नमः। ॐ दण्डकारण्यवर्तनाय नमः। ॐ अहल्याशापविमोचनाय नमः। ॐ पितृभक्ताय नमः। ॐ वरप्रदाय नमः। ॐ जितेन्द्रियाय नमः। ॐ जितक्रोधाय नमः। ॐ जितमित्राय नमः। ॐ जगद्गुरवे नमः। ॐ वृक्षवानरसङ्घातिने नमः। ॐ चित्रकूटसमाश्रयाय नमः। ॐ जयन्तत्राणवरदाय नमः। ॐ सुमित्रापुत्रसेविताय नमः। ॐ सर्वदेवादिदेवाय नमः। ॐ मृतवानरजीवनाय नमः। ॐ मायामारीचहन्त्रे नमः। ॐ महादेवाय नमः। ॐ महाभुजाय नमः। ॐ सर्वदेवस्तुताय नमः। ॐ सौम्याय नमः। ॐ ब्रह्मण्याय नमः। ॐ मुनिसंस्तुताय नमः। ॐ महायोगिने नमः। ॐ महोदराय नमः। ॐ सुग्रीवेप्सितराज्यदाय नमः। ॐ सर्वपुण्याधिकफलाय नमः। ॐ स्मृतसर्वौघनाशनाय नमः। ॐ आदिपुरुषाय नमः। ॐ परमपुरुषाय नमः। ॐ महापुरुषाय नमः। ॐ पुण्योदयाय नमः। ॐ दयासाराय नमः। ॐ पुराणपुरुषोत्तमाय नमः। ॐ स्मितवक्त्राय नमः। ॐ मितभाषिणे नमः। ॐ पूर्वभाषिणे नमः। ॐ राघवाय नमः। ॐ अनन्तगुणगम्भीराय नमः। ॐ धीरोदात्तगुणोत्तमाय नमः। ॐ मायामानुषचारित्राय नमः। ॐ महादेवादिपूजिताय नमः। ॐ सेतुकृते नमः। ॐ जितवाराशये नमः। ॐ सर्वतीर्थमयाय नमः। ॐ हरये नमः। ॐ श्यामाङ्गाय नमः। ॐ सुन्दराय नमः। ॐ शूराय नमः। ॐ पीतवाससे नमः। ॐ धनुर्धराय नमः। ॐ सर्वयज्ञाधिपाय नमः। ॐ यज्विने नमः। ॐ जरामरणवर्जिताय नमः। ॐ शिवलिङ्गप्रतिष्ठात्रे नमः। ॐ सर्वापगुणवर्जिताय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ परैज्योतिषे नमः। ॐ परन्धाम्ने नमः। ॐ पराकाशाय नमः। ॐ परात्पराय नमः। ॐ परेशाय नमः। ॐ पारगाय नमः। ॐ पाराय नमः। ॐ सर्वदेवात्मकाय नमः। ॐ परस्मै नमः। इति श्रीराम।